श्रीरामरक्षास्तोत्रम्। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः, अनुष्टुप् छन्दः, श्रीसीतारामचन्द्रो देवता, सीताशक्तिः, श्रीमद्धनुमानकीलकं, श्रीरामचन्द्रप्रीत्यर्थे रामरक्षा स्तोत्रजपे विनियोगः। ध्यानम्। ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्प्रतिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल्लोचनं निराधाभं नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम्। सासीतोन धनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्प्रातुमाविर्भूतमजं विभुम्। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां शिरो मे राघवः पातु पालं दशरथात्मजः। कौसल्यो दृशौ पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जमदग्निजित् मध्यं पातु करन्ध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिं पातु शक्तिनी हनुमत्प्रभु उरो रघुत्तमः पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रितः पातु रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायु सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्यूमचारिणः छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्यस्य करस्था सर्वसिद्धय। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हर यथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिक। आरामः कल्पवृक्षाणां विराम सकलपदाम् अभिराम स्त्रीलोकानां रामः श्रीमान् स नः प्रभु। तरुणो रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ। फलमूलाशिनौ धान्तौ तापसा ब्रह्मचारिणौ पुत्रो दशरथसहितो भ्रातुरो रामलक्ष्मणौ। शरण्यो सर्वतत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतां नो रघोत्तमौ। आतसज्जधनुषा विषुस्पृशा वक्षयाशुगनिषङ्गसङ्गिनौ। रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवचखड्गी चापबाणधरो युवा गच्छन् मनोरथानश्च राम पातु स लक्ष्मणः। रामो दाशरथिशूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्ण कौसल्यो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकीवल्लभः श्रीमान् प्रमेयपराक्रमाम्। इत्येतानि जपेन्नित्यं मद्भक्तश्रद्धयान्वितः। अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशय। रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नामभिर्वै न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम्। राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं। राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणो मनसा स्मरामि। श्रीरामचन्द्रचरणो वचसा गृह्णामि। श्रीरामचन्द्रचरणो शिरसा नमामि। श्रीरामचन्द्रचरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयाळु। नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा। पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं। कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखं वन्दे वाल्मीकिकोकिलम्। आपादामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानामर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणि सदा विजयते रामं रामेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामं नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलय सदा भवतु मे भो राम मामुद्धर। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्रीबुधकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।